ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीहयग्रीवाय नमः विधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तत्त्वसंग्रहः तमोवाद विषये वक्तव्यांशाः श्वः प्रस्तुताः अद्य एकः नव्यन्याये अतीव सूक्ष्मः अंशः पङ्क्तौ प्रतिपादितः परन्तु सः इदानीं न विस्तरेण विव्रियते कुतः चेत् तत्र अतिसूक्ष्मत्वात् किञ्चित् व्याप्तिप्रकरणानन्तरं व्याप्तिप्रकरणनिरूपणानन्तरं निरूप्यते कुतः चेत् तत्र अवगमने क्लेशः भवति अतः तत्र तस्य विषयं पश्चात् वक्ष्यामि. पुस्तकं दृश्यते खलु? आम्, तत्र यथा गोः एकशफवत्वम् एतद् दूषणत्रयरहितः धर्मः लक्षणं यथा गोः सहस्नादिवत्वं स एव असाधारणधर्मः इत्युच्यते. लक्ष्यतावच्छेदकसमनीयतत्वम् असाधारणत्वम् इति अत्र एकः अंशः प्रधानतया अवधेयः. लक्ष्यतावच्छेदकम् इति एकं पदम् अत्र प्रसङ्गात् आगतम्. अत्र अवच्छेदकः इति कश्चन शब्दः उपयुक्तः वर्तते. एवम् अवच्छिन्नः इति तस्य प्रतिद्वन्द्विशब्दः. यथा आधारः इत्येतस्य प्रतिद्वन्द्विशब्दः अधिकरणम् इति आधाराधेयभावः इति आधारशब्दस्य आधारोऽधिकरणम् इति पाणिनीयं सूत्रमेव वर्तते. पिता इति पुत्रः इति भर्ता भार्या राजा प्रजा इति एवं रीत्या तत्र परस्परसम्बन्धिनः प्रतिद्वन्द्वी इति कैश्चिदुच्यते. प्रतिद्वन्द्वी इति शब्दः किञ्चिदिव विवादास्पदः भवेत्. प्रतिद्वन्द्वी इति मास्तु, प्रतिसम्बन्धी इति. कुतः चेत् तस्य तेनैव सम्बन्धः भवति. स्वस्वामिभावः इति उच्यते. इदानीम् अहं स्वामी चेत् इदं मम स्वम् इति. अत एव तमिळ्भाषायां स्वत्तु इति, स्वत्तु इति स्वत् स्वत्वम् इति स्वत्तु इति जातम् इति मम एतदुपरि मम सम्पूर्णतः कण्ट्रोल् अधीनत्वम् एतत् मदधीनम् इत्यस्मिन् अर्थे स्वत्वं स्वं स्वामी स्वस्वामिभावसम्बन्धः इति. अहं स्वामी चेत् इदं मम स्वं. तदुपरि त्वप्रत्यय योज्यते चेत् स्वत्वं स्वामित्वम् इति. तद् तस्योपरि मम स्वामित्वमस्ति इति उच्यते. तस्मिन् मन्निरूपितं स्वत्वं वर्तते इति स्वस्वामिभावः, निरूप्यनिरूपकभावः, पितृपुत्रभावः, भार्याभर्तृभावः अथवा पतिपत्नीभावः इति. भावशब्दं योजयित्वा उभावपि सम्बन्धिनौ शब्दतः वदन्ति. अत्र अवच्छेदक इति आगतं. कोऽयम् अवच्छेदः, अवच्छेदकः इति प्रश्नः आगच्छति. अत्र एकः अतीव प्रधानः अंशः अवगन्तव्यः. नव्यन्याये सर्वत्रापि धर्मद्वारा एव पदार्थानां पृथक्कृत्य ज्ञानम् अवाप्यते. उदाहरणार्थम् इदानीं घटः पटः इति पदार्थद्वयं वर्तते इति चिन्तितम्. घटस्य पटस्य च को भेदः इति प्रश्नः क्रियते चेत् तत्र लौकिकाः
कदाचित् उपहसेयुः कोऽयं प्रश्नः घटस्य पटस्य को भेदः इति घटः घटः पटः पटः इति प्रश्नः कः अयं प्रश्ने एव न समीचीनः यद्यपि साहित्यशास्त्रे उच्यते साहित्ये अथवा सुभाषितं प्रसिद्धं वर्तते काकः कृष्णः अपि कः कृष्णः को भेदः पिक काकयोः वसन्तकाले सम्प्राप्ते काकः काकः पिकः पिकः इति अतीव अद्भुतं संस्कृतभाषायाः वैशिष्ट्यम् एवं बहु वर्तते तत्र सुभाषितरत्नभाण्डागारे एवं बहु वर्तते हंसश्वेतः बकश्वेतः कोभेदः कोभेदो बकहंसयोः नीरक्षीरविवेकेतो हंसो हंसः बको बकः इति हंसः तत्र केचित् वदन्ति तत्र एक्स्टिङ्क्ट् तथा डैनसार् इत्यादिकम् एक्स्टिङ्क् जातं तथा इदानीम् अदृश्यं जातं तथा नास्ति हंसः इति तत्र दिव्यं दिव्यपक्षी सः मानससरोवरे वसति इत्यादिकं पौराणिकप्रक्रिया उच्यते तस्य तु अध्यात्मशास्त्रदृष्ट्या अर्थान्तरं वर्तते तदा स्तां परन्तु हंसः किं करोति इति उच्यते चेत् कश्चित् नीरं क्षीरं च मिलित्वा स्थापयति चेत् हंसः तस्मात् केवलं क्षीरं स्वीकरोति नीरं तथैव अवतिष्ठते एवं सम्भवति वा न वा इत्यादि चर्चा तु अन्या परन्तु तत्र एवं प्रथा वर्तते पुराणेषु नीरक्षीरविवेकः हंसक्षीरन्यायः इति इत्येवमस्ति चेत् अर्थः कः इति चेत् गुणग्राही यः भवति सः गुणानेव गृह्णाति दोषान् न गृह्णाति वयम् अस्मादृशाः किं कुर्मः चेत् प्रायेण अन्यत्र विद्यमानान् दोषानेव प्रधानतया पश्यामः एवं कुमारिलभट्टाः सम्यक् वदन्ति श्लोकवार्तिके तत्र दोषो ह्यविद्यमानोऽपि तच्चित्तानां प्रकाशते स विचाराः आस्ताम् प्रकृते तावत् इदानीं तत्र घटपटयोः कः भेदः अथवा भेदः किं कृतः कस्मात् कारणात् घटः पटापेक्षया भिद्यते इति प्रश्नः क्रियते चेत् घटः पटः इति उभयोः वस्तुनोः भेदकारणं घटत्वं पटत्वञ्च घटत्वं पटत्वञ्च घटपटयोः भेदकारणम् अतः घटत्वम् इति घटे घटत्वं वर्तते पटे च तन्नास्ति अतः घटशब्दस्य निर्वचनम् अथवा घटः इत्यस्य कोऽर्थः इति नव्यन्यायदृष्ट्या प्रश्नः क्रियते चेत् घटत्वाश्रयः घटः पटत्वाश्रयः पटः घटपटयोः को भेदः इत्युक्ते घटे घटत्वं वर्तते पटे पटत्वं नास्ति वर्तते घटे पटत्वं नास्ति पटे घटत्वं नास्ति इति चेत् इदानीं घटं पटापेक्षया कः धर्मः पृथक्त्वेन प्रदर्शयति घटस्य ज्ञानम् इतरभिन्नतया इदानीं घटः इति इदानीम् उदाहरणार्थम् अत्र बहूनि वस्तूनि सन्ति तत्र लेखनी वर्तते अत्र एतद् वर्तते अत्र किमपि कार्ड् वर्तते बहूनि वस्तूनि सन्ति इयं लेखनी इतरपदार्थेभ्यः कथं भिद्यते इति चेत् अत्र लेखनीत्वम् इति धर्मः अत्र असाधारणः वर्तते इति तत्र तस्य तत्रापि किमर्थं लेखनी लेखन्यां विद्यमानधर्मस्य लेखनीत्वम् इत्येव किमर्थं नाम सर्वदा त्वप्रत्ययं योजयित्वा वदन्ति खलु भवन्तः इति केचन पृच्छन्ति चेत् तत्र व्याकरणशास्त्रे पाणिनीयं सूत्रं वर्तते तस्य भावस्त्वतलौ तस्य भावः भावशब्दस्य पुनः बहवः अर्थाः वर्तन्ते भावः इत्यस्य अत्र अस्मिन् स्थले असाधारणधर्मः इत्यर्थः व्याकरणशास्त्रदृष्ट्या अपि अस्मिन् स्थले भावः इति शब्दस्य असाधारणधर्मः इत्यर्थः
व्याकरणशास्त्रे एव भावे भावेक्यचे इति उच्यते। तत्र तादृशस्थले भावो नाम धात्वर्थः इति तथा भावे प्रयोगः इति उच्यते। भावे प्रयोगः चेत् कोऽर्थः, कस्मिन् भावे इति प्रश्नः क्रियते चेत् चैत्रेण सुप्यते इति भावे प्रयोगस्य उदाहरणम् इति चेत् कोऽर्थः, तत्र भावार्थकधातुः इत्येतत् तत्र कर्म कर्म अकर्मकधातुः इति नाम तस्य। अकर्मकधातुः इत्येतत् कोऽर्थः इति चेत् यस्य धातोः कर्माकांक्षा नास्ति, यथा रामः फलं खादति इति उच्यते चेत्, खादति इति अयं धातुः सकर्मकधातुः, कुतः किं खादति, यदै साप्डेनान् वाट् डस् हि ईट् इति एवं प्रश्नः भवति, तस्मात् सः कर्माकांक्षा भवति, कर्माकांक्षायाः तत्र प्रशमनमपि जायते, किं खादति, फलं खादति। तदेव तत्र फलं खादति इति उच्यते चेत् कर्तरिप्रयोगे, एवं रामः स्वपिति इति उच्यते चेत् तदानीं कर्तरिप्रयोगः, रामकर्म रामः इति चेत् स्वापकर्ता रामः इति, तस्य कर्मणि प्रयोगः इति न उच्यते। रामः स्वपिति इत्यस्य पेसिव् वाय्स् किं, रामेण सुप्यते इति, रामेण सुप्यते इति कर्मणि प्रयोगः वा चेत् कर्मणि प्रयोगः न, भावे प्रयोगः इति उच्यते। किमर्थं कर्मणि प्रयोगः, कर्मैव नास्ति खलु, कथं कर्मणि प्रयोगः भवति। रामः किं स्वपिति इति तत्र प्रश्नः अस्ति वा, प्रश्ने एव न भवति इति आङ्ग्लभाषायां तस्य इन्ट्रान्सिटिव् वर्ब् इति वदन्ति। अतः रामेण सुप्यते इति कर्मणि प्रयोगः इति न उच्यते, भावे प्रयोगः इति उच्यते। कुत्र भावे प्रयोगः इति वक्तव्यं, कुत्र कर्मणि प्रयोगः इति वक्तव्यम् इति प्रश्नः क्रियते चेत् तत्र व्याकरणशास्त्रे एते सर्वे फण्डमेण्टल् विषयाः, मूलभूताः विषयाः, व्याकरणशास्त्रविद्वांसाः अपि न जानन्ति बहवः। किमर्थं भावे प्रयोगः इत्येव अस्य नाम, तस्य कर्मणि प्रयोगः इत्येव तस्य नाम किमर्थम् इत्येतत् तत्र कर्माकाङ्क्षायाः असत्वात् अकर्मकधातवः इति। एवं संस्कृतभाषायाम् अन्यदपि वर्तते, द्विकर्मकधातवः इति। द्विकर्मकधातवः के इति तस्यापि लिस्ट् वर्तते, अकर्मकधातूनां तत्र वृद्धिक्षेभये जीवितमरणं श्रुतं वा? अन्यथा श्रुतं, किन्तु षोडश इति संख्या स्मर्यते। तदेव वृद्धिक्षयभयजीवितमरणं लज्जासत्तास्थितिजागरणं शयनक्रीडा द्युतिदीप्त्यर्थं धातुगणं तम् अकर्मकमाहुः इति वर्तते। एवं द्विकर्मकधातोः अपि अत्रैव यदि भवताम् आवश्यकता अस्ति, इदानीम् अस्माभिः तस्य विषये एकं पुस्तकं प्रकटीक्रियमाणं वर्तते। एवं तत्र गोपालः गां दुग्धं दोन्ति इति दुहधातुः, एवं याचधातुः बलिं व्यवसुधां याचते इति याचधातुः, गुरुं धर्मं पृच्छति इति, गुरुं धर्मं पृच्छति इति तत्र पृच्छधातुः, कं पृच्छति, गुरुं पृच्छति, किं पृच्छति, धर्मं पृच्छति। परन्तु तत्र मर्म मर्म एकं वर्तते, गुरुं धर्मं पृच्छति इत्यस्य कर्मणि प्रयोगः कथम् इति चेत् गुरुः धर्मः पृच्छते इति न भवति। गुरुं धर्मः पृच्छते इति अथवा गुरुं धर्मः पृच्छते इति, तत्र प्रधानकर्म अप्रधानकर्म इति भवति। प्रधानं कर्म एव तत्र प्रथमाविभक्त्यन्तं भवति कर्मणि प्रयोगे, अन्यत् द्वितीयायामेव तथैव अवतिष्ठति इति बहवः सूक्ष्मांशाः। एवञ्च प्रकृते किमर्थम् आगतम् इति चेत् तत्र घटः पटः इति अनयोः भेदः, इदं सर्वं मया उच्यते इति
मद्विषये मम विषये मम अहङ्कारः इति तथा नास्ति. अस्माकम् आचार्यैः अतीव फण्डमेण्टल् रूपेण एतत् अतीव विस्तरेण विवर्यमाणमासीत्. अतः मया सर्वम् इदम् उच्यते. प्रायः लक्ष्ये विद्याविशेषणम् इति तत् लक्ष्यतावच्छेदकं किमस्ति अधिकं भवद्भिः एव ज्ञायते अग्रे इति अहम् उक्त्वा गच्छेयुः प्राचीनः. अतः तत्र घटः पटः इत्यनयोः भेदः कथम् इत्येतत् घटत्वं पटत्वम् इत्येताभ्याम् इति मध्ये कश्चन विषयः प्रारब्धमेव कः इति इदानीं विस्मृतं. तद् तत्कथनार्थम् इदं सर्वम् आगतम्. अस्तु, स्मर्यते चेत् वदामि भवति पश्यामः. एवञ्च घटः इत्यस्य पटः इत्यस्य च को भेदः इत्युक्ते घटो नाम घटत्वाश्रयः, पटो नाम पटत्वाश्रयः. एवञ्च घटस्य घटेतरभेदे किं कारणम्? घटः घटेतरभिन्नः इति वक्तुं शक्यते खलु? कथम् इत्येतत् घटः इति घटेतरते किं? पटादिकं सर्वं, पटः, कुड्यं, कुसूरम्, अन्यत् सर्वं, तद्भेदः कुत्र वर्तते? घटे वर्तते. घटापेक्षया इतरते सर्वं कुड्यकुसूरादि, पटकुड्यकुसूरादि, तद्भेदः घटे, घटेतरभेदः इति उच्यते. The set theory मध्ये ए कॉम्प्लिमेंट कॉम्प्लिमेंट इति उच्यते. तदेव ए कॉम्प्लिमेंट तद् व्यतिरिक्तं सर्वं, पुनः तस्य व्यतिरिक्तं एतदेव इति. तत्र बौद्धानाम् अपि अपोह बाधः तदेव अस्ति खलु, तद् भिन्न भिन्नत्वमेव. पुनः उच्यतां, तत्र बौद्धानामपि अपोहवाद इति तेषां सिद्धान्तः वर्तते. तथा नास्ति. अपोहवादः तावत् तत्र अपोहवादः इत्यस्य कोऽर्थः चेत् घटे घटत्वम् इति यद्वर्तते तद् भावरूपं न इति वदन्ति. अस्माभिः किमुच्यते, यद्यपि सः विचारः अतीवगहनः दर्शनक्षेत्रसम्बद्धः, तद्विषये बहु बहु वक्तव्यमस्ति. तत्र घटे विद्यमानं घटत्वं वर्तते खलु, तत् अघटव्यावृतिरूपम् इति वदन्ति. अघटव्यावृतिरूपम् इत्यस्य अस्माकमपि तत्र सम्मतिः वर्तते. परन्तु ते किं वदन्ति चेत् घटे घटत्वरूपं भावरूपः धर्मः कोऽपि नास्ति इति वदन्ति. अतः सः अतीवगहनः विषयः, परन्तु वास्तवः भवद्भिः उच्यते. परन्तु तेषां सिद्धान्तस्य अस्माकं सिद्धान्तस्य च अस्ति महान् भेदः. तद्विषये एव बहु बहु चर्चा वर्तते कुसुमाग्रिग्रन्थात्. ते किं यद्यपि व्यावर्तकांशः यद्यपि वर्तते, व्यावर्तकः नाम इतरभेदप्रतिपादकः अंशः, परन्तु तैः किमुच्यते घटत्वम् इति भावः, भावरूपपदार्थः कोऽपि नास्ति इति उच्यते घटे. केवलम् अघटव्यावृत्तिमात्रं वर्तते इति ते वदन्ति. घटत्वं नाम अघटव्यावृत्तिः इति तावन्मात्रम् इति वदन्ति. अस्माभिः तथा न उच्यते. अस्माभिः किमुच्यते चेत् तत्र घटत्वम् इति पासिटिव् एण्टिटि किमपि भवति, यस्मिन् इट् इस् एम्बेडेड् वित् इतरभेद. घटेतरभेद इस् आल्सो एम्बेडेड् इन् दट् घटत्वम्. But it is not a negative entity. Tahi kim uchyate, it's a negative entity iti uchyate. Swami, tarhi tatra tesham mate apoha nama abhava rupam eva, tadeva chindaniyam. Apoha iti agata apoha, apoha iti vyavrtihi iti. Agata apoha iti eva. Parantu asma bhi kim uchyate, there are two aspects, ghatatvam nama, ateva kinnama ghatatvam. इति प्रश्नः क्रियते चेत् तत्र किमुच्यते अस्माभिः? घटेतरावृत्ति, घटेतरावृत्ति अविद्यमानत्वे सति निखिलघटवृत्तित्वम् इति उच्यते. टू डैमेन्शन्स्, अंशद्वयं तत्र घटत्वे वर्तते. एकः अंशः तावत् घटेतरव्यावृत्तिः इति, घटेतर अविद्यमानम्, अविद्यमानः धर्मः घटत्वम् न तावन्मात्रं निखिलघटवृत्तिः. निखिलघटवृत्तिः इति वक्तव्यं चेत् इट् शुड् बि अ पासिटिव् एण्टिटि. सः धर्मः अतिसूक्ष्मः, अब्स्ट्राक्ट् एव.
घटत्वम् इति यदुच्यते तत् अतीव अब्स्ट्राक्ट् न तत्र एवं यथा लेखनी इति यथा मूर्तं वस्तु तथा नास्ति तत् परन्तु इट्स् अ पासिटिव् एण्टिटि इति अस्माभिः उच्यते तैस्तावत् अघ घटेतरव्यावर्तकं इति तावन्मात्रम् उच्यते कुतः चेत् धर्मधर्मिभावः नाङ्गीक्रियते तस्य कारणानि तैः उच्यमानाः युक्तयः बहवः बह्व्यः सन्ति तत्र ते प्रश्नं पृच्छन्ति तत्र घटः इति घटे विद्यमानधर्मः घटत्वं घटत्वे विद्यमानधर्मः घटत्वं पुनः घटत्वत्वे विद्यमानः धर्मः घटत्वत्वरूपः इति वक्तव्यं खलु तदानीमेव मनवस्थादोषः भवति घटत्वत्वत्वत्वत्वत्व इति एवम् आक्षेपं कुर्वन्ति तस्य समाधानम् एतैः बहु समीचीनम् उच्यते परन्तु अत्रापि विषयः यो अतीव गहनाः एते विचाराः अस्माभिः तार्किकैस्तावत् घटे विद्यमानः धर्मः घटत्वम् इति तस्य भावस्तुतलौ इति सूत्रेण घटत्वम् इति रूपं वैयाकरणसम्मतं साध्यते तदुपरि घटत्वे विद्यमानधर्मः घटत्वम् इति उच्यते अस्माभिः परन्तु अस्माभिः तत्र अवरोधः क्रियते घटत्वम् इति तत्र घटत्वत्वं नास्ति कुतः घटत्वञ्च घट एव इति घटरूपमेव भवति इति तस्य समर्थनं क्रियते विस्तरेण तदग्रे उच्यते परन्तु वैयाकरणाः किं वदन्ति चेत् घटत्वम् इत्यपि असाधुः इति कुतः चेत् स्वरूपप्रत्ययो नेष्टः इति कश्चन नियमः एकप्रत्ययस्य उपरि पुनः स एव प्रत्ययः नयोजयितुं शक्यते स्वरूपप्रत्ययो नेष्टः इति एकं वार्तिकं वा किमपि अस्ति यथा इदानीम् अस्माभिः उच्यते किं रूपत्वव्याप्य जातिमध्वान् इति अथवा घटत्वत्ववद्वान् इति उच्यते चेत् वधु प्रत्ययद्वयं नयो घटः स्यास्ति इति घटवान् इति घटवद्वान् इति उच्यते चेत् अस्माभिः तार्किकैः उच्यते तत् घटः अस्य अस्ति इति घटवान् यथा इदानीम् एतत् अस्य फलकस्य मदुपरि मत्पुरतः एकं फलकं वर्तते तदुपरि एकः घटः वर्तते इति चिन्तितम् घटवत् किं फलकं घटः अस्य अस्ति इति घटवत् फलकम् इति तत् फलकं कुत्र वर्तते भूतले वर्तते तस्मात् घटवद्वत् भूतनम् इति वक्तुं शक्यते वा इत्युक्ते अस्माभिः उच्यते तार्किकैः वैयाकरणैः नाङ्गीक्रियते तथा मास्तु किमर्थं क्लेशः अनुभूयते घटवद्विशिष्टः इति उच्यताम् इति ते वदन्ति प्रकारान्तरं वर्तते किमर्थम् असाधुशब्दस्य प्रयोगः क्रियते परन्तु अत्र त्वप्रत्ययविषये तु तत्र किं भवति इति चेत् अग्रे आगच्छति अयं सर्वोपि विषयः तत्र इदानीं तत्र ये इयम् एका लेखनी इति उच्यते एका लेखनी इति उच्यते चेत् अत्र विद्यमानसङ्ख्या का एकत्वसङ्ख्या एका इति उच्यते चेत् एकवान् इति वक्तव्यं वास्तवतया एकवती लेखनी परन्तु तत्र एकं वार्तिकं वर्तते गुणवचनान् मतुको लुगिष्ठः गुणवाचकात् मतुप् शब्द गुणवाचकात् शब्दात् उपरि प्रयुज्यमान मतुप् प्रत्ययस्य लोपः भवति गुणवचनात् मतुपः लुगिष्ठः गुणवचनात् गुणवाचकात् मतुपः मतुप् प्रत्ययस्य मतुप्रत्ययः इति प्रसिद्धः इति मतुप्रत्ययः तस्य विषयः ज्ञायते खलु प्रसिद्धः तद्धितप्रत्ययः नित्ययोगेति शायने भवन्ति मतुपादयः इति तत्र एका कारिका वर्तते समीचीना केषु अर्थेषु भवन्ति मतुपादयः अर्थाः परन्तु पाणिनिसूत्रं तदस्यास्त्यस्मिन् इति मतुप् तदस्य अस्ति अस्मिन् अस्ति इत्यर्थे मतुप्रत्ययः भवति
अतः अस्मिन्नस्ति अथवा अस्य अस्ति उभय उभयेऽस्मिन्नपि अर्थे तत्र मतु प्रत्ययः भवति. अतः तैः किमुच्यते चेत् स्वरूपप्रत्ययो नेष्ठा इति उक्त्वा तत्र तथा क्रियते. परन्तु अस्माकं तार्किकैः तावत् अस्माभिः उच्यते यथा इदानीं कश्चित् सैण्टिस्ट् वर्तते तस्य किमपि नूतन एक्विप्मेण्ट् आवश्यकं भवति. यः तस्य एक्विप्मेण्ट् सप्लै करोति तेन तादृश एक्विप्मेण्ट् देयं भवति. अस्माकं सविधे नास्ति चेत् निर्मीय दीयताम् इति उच्यते खलु सैण्टिस्ट् जनैः. तद्वत् इदानीं एका लेखनी इति उच्यते चेत् अत्र विद्यमानसङ्ख्या एकत्वसङ्ख्या. तादृश एकत्वसङ्ख्यायां विद्यमाना जातिः का? एकत्वत्वजातिः. किं भवत्वत्वा इति द्वयं द्विवारं प्रयोगः क्रियते चेत् अस्माकं सः तस्य अर्थस्य द्योतनाय शब्दः आवश्यकः. अतः अस्माभिः तत्र एकत्वत्वम् इति तत्र शब्दः उपयुज्यते साधुशब्दत्वेन. एवञ्च प्रकृते किमिति चेत् तत्र एकत्वत्वपर्यन्तं वर्तते, एकत्वत्वम् इति नास्ति इति. एवञ्च प्रकृते पुनः तत्र लक्ष्यतावच्छेदकम् इति लक्ष्यं तदुपरि घटः पटः इति आगच्छति चेत् घट घटं पटादिभिः पृथक्कृत्य यः कः धर्मः प्रदर्शयति चेत् घटत्वरूपो धर्मः. कुत चेत् तत्र घटमात्रे घटत्वं वर्तते, घटभिन्ने कुत्रापि नास्ति. अतः भेदकः धर्मः कः? भेदकारणभूतः घटस्य पटाद्यपेक्षया भेदकारणभूतः धर्मः कः? घटत्वम्. कश्चन प्रश्नः सर्वदा मम भवति, अधुना धर्मः इति उच्यते तर्हि तत्र धर्मः द्रव्याश्रयः इत्येव खलु? यदि घटत्वं स्यात् तर्हि घटत्वं घटः घटत्वाश्रयः इति वदामः. तर्हि इदं घटत्वं यदस्ति तत् तत् सप्तपदार्थेषु कुत्र अस्ति? तत्र गुणः तु नास्ति, धर्मः यदि धर्मः तु गुणः नास्ति, कीदृश पदार्थः एषः? अत्र प्रश्नः तु उत्तमः. तत्र प्रश्नस्य किञ्चिदेव परिष्कारं कृत्वा अहमेवं पृच्छामि. तत्र घटः इति उच्यते चेत् घटत्वाश्रयः इति उच्यते खलु. घटत्वम् इति उच्यते चेत् तस्य कथं ज्ञानं भवति इति प्रश्नः बहुभिः क्रियते, सविचारः एकः. घटत्वम् इति धर्मः कुत्र अन्तर्भवति इत्येते, तत्र घटत्वम् इति तार्किकदृष्ट्या टेक्निकलि स्पीकिङ्ग् इयम् एका जातिः. घटत्वम् इत्येतत् यद्यपि धर्मत्वेन अस्माभिः अङ्गीक्रियते चेदपि धर्मशब्दः सामान्यशब्दः. धर्मः इत्येतत् कोऽर्थः? धर्मिणि विद्यमानः कश्चन विशेषः. अतः तत्र घटत्वम् इति घटे विद्यमानधर्मः इति उच्यते चेत् तत्र घटत्वम् इति पदार्थः कुत्र अन्तर्भवति चेत् जातौ सामान्ये अन्तर्भवति. प्रश्नः कः? अन्यः प्रश्नः घटः घटत्वम् इत्येव कश्चन तत्र प्रयोगं करोति चेत् तदानीम् अस्माभिः व्याख्यानं किं क्रियते? घटे विद्यमानधर्मः इति व्याख्यानं क्रियते. इदानीं घटत्वज्ञानं प्रति घटज्ञानं कारणं, घटज्ञानं प्रति घटत्वज्ञानं कारणं, तदानीम् अन्योन्याश्रयः भवति खलु इति प्रश्नः. अयमेव प्रश्नः बौद्धैः क्रियते. घटत्वम् इति धर्मपुरस्कारेणैव सर्वेषां पदार्थानां ज्ञानं भवति इति उच्यते चेत् तदानीं घटत्वज्ञानं तत्र घटत्वज्ञानात् घटः इति ज्ञायते इति उच्यते. परन्तु भिन्नाम घटत्वम् इति प्रश्नः क्रियते चेत् भवद्भिः उच्यते घटे विद्यमानधर्मः इति उच्यते. तर्हि प्रथमतः घटज्ञानं कथं जातम् इति अयम् अतीव महान् प्रश्नः. अस्य उत्तरं तु समीचीनं वर्तते. तत्र
निष्कर्षप्रयोगे अप्यपि भवति पुनस्तस्य धर्मी विशेषः इति तत्र तत्त्वमुक्ताकलापाख्यग्रन्थे वेदान्तदेशिकैः आरम्भे एव अस्य विषयः बहु सम्यक् निरूप्यते. तं विषयम् अवश्यं निरूपयामि अनन्तरम्. परन्तु घटत्वम् इति पदार्थः कुत्र अन्तर्भवति? जातौ अन्तर्भवति. कुतः? सामान्यरूपः निखिलघटवर्ती धर्म सामान्यः अथवा जातिः तत् इति भवतां प्रश्नस्य साक्षात् उत्तरम्. परन्तु अत्र ज्ञातव्याः अंशाः बहवः वर्तन्ते, तस्य विषयं पुनः वदामि. एवञ्च प्रकृते अत्र लक्ष्य तावच्छेदकः इति एकक्षणं स्थीयताम्. इदानीं तत्र घटम् इतरपदार्थापेक्षया कः व्यावर्तयति चेत् घटत्वं व्यावर्तयति. अतः इतरभिन्नत्वेन ज्ञानं व्यावृत्तिः. व्यावृत्तिः इत्यस्य द्वेधा विवरणम् एतत्. व्यावृत्तिर्नाम इतरभेदः इत्यपि उच्यते. इतरभिन्नत्वेन ज्ञानम् इत्यपि उच्यते. ज्ञानपर्यन्तमपि निर्वचनं क्रियते कदाचित्, अथवा केवल इतरभेदः. इतरभेदः चेत् घटः इति, घटेतरभेदः इति. एवमेव तत्र व्यावर्तकः इत्यस्मिन् अर्थे अवच्छेदकः इति. अवच्छेदकः चेत् छेदः इत्येतत् कोऽर्थः? विभागं कृत्वा प्रदर्शयति. छेदनम् इत्येतत् कोऽर्थः? यथा इदानीं फलं वर्तते, फलस्य छेदनं कृत्वा खलु अस्माभिः खाद्यते. तत् विभागः क्रियते. एक कदलीफलं वर्तते, सम्पूर्णकदलीफलम् एवं खादितुं शक्यते वा चेत् न शक्यते. तस्य एवं कृत्वा तत्र पाश्चात्यजनाः साक्षादेवं तत्र दन्तैः एव तस्य भेदं कृत्वा एवम् उच्छिष्टं कृत्वा खादन्ति. तत्र भारतीयक्रमः कीदृशः चेत् आचारशीलाः एवं तस्य हस्ताभ्याम् एवं कृत्वा अनन्तरम् एवं खादन्ति, छेदनं कृत्वा खादन्ति इति. खादनार्थं छेदनम्, अत्र ज्ञानार्थं छेदनम् चेत् घटः ज्ञातव्यश्चेत् घटेतरज्ञातव्यम्. घटेतरज्ञानं घटघटेतरज्ञान अवाप्तौ किं मूलभूतं कारणं? यत् घटे विद्यमान घटत्वाख्यः धर्मः. तादृश घट घटत्वरूपः धर्मः घटम् अवच्छिनत्ति, इतरभिन्नत्वेन प्रदर्शयति, घटं घटेतरात् व्यावर्तयति. अतः अवच्छेदकघटे विद्यमानः अवच्छेदकधर्मः कः? घटत्वम् इति उच्यते. एवं लक्ष्यतावच्छेदकः इति. लक्ष्यं किम्? अत्र गौः लक्ष्या इति स्वीक्रियते. तदानीं लक्ष्यम् इति साधारणशब्दः, यत्किमपि लक्ष्यं भवितुमर्हति. तादृशलक्ष्ये विद्यमानः असाधारणधर्मः लक्ष्यतावच्छेदकः इति उच्यते. लक्ष्ये अनेके असाधारणधर्माः भवन्ति चेत् लक्ष्यतावच्छेदकं किम् इत्येतत् तत्तत् सन्दर्भानुरोधेन तत्तत् स्वीकर्तव्यम् इति. लक्ष्ये अवच्छेदकः लक्ष्ये यद्विशेषणं तत् लक्ष्यतावच्छेदकम्. लक्ष्यतावच्छेदकं नाम लक्ष्यता अवच्छेदकं वा? तत्र लक्ष्य तत्र व्याकरणशास्त्रदृष्ट्या विश्लेषणं क्रियते चेत् लक्ष्यतायाः अवच्छेदकः. इदमेव लक्ष्यं. लक्ष्ये विद्यमानः असाधारणधर्मः लक्ष्यता इति. त्वप्रत्ययः तल् प्रत्ययः इति प्रत्ययद्वयम्. यथा घटे विद्यमानः असाधारणधर्मः घटत्वम् अथवा घटता इति अपि वक्तुं शक्यते. तस्य भावस्त्व तलौ इति त्वप्रत्ययः एकः, तल् प्रत्ययः एकः. घटत्व घटतल् इति न भवति, तत्र व्याकरणप्रक्रियानन्तरं घटता इति भवति.
परन्तु तत्प्रत्ययः प्रकारान्तरेषु अपि अर्थान्तरेषु अपि भवति, जनानां समूहः जनता इति, तत्र जनस्य असाधारणभावः जनता इति न, तत्र समूहार्थे तत्प्रत्ययः विधीयते, जनानां समूहः जनता इति। परन्तु अत्र परं लक्ष्ये विद्यमानः असाधारणधर्मः लक्ष्यता, लक्ष्यतामवच्छिनत्यः धर्मः सः लक्ष्यतावच्छेदकः। किमर्थं लक्ष्यत्वावच्छेदकः इति किमर्थं नोक्तम् इति चेत्, उदा तत्र उच्चारणसौकर्यार्थ लक्ष्यत्वावच्छेदकः इति उच्यते चेदपि स एव अर्थः, लक्ष्यतावच्छेदकः इत्युच्यते चेदपि स एव अर्थः, कुतः समानार्थकौ इमौ प्रत्ययौ। अतः लक्ष्यताम् अवच्छिनत्ति, लक्ष्यताम् इतरभिन्नत्वेन प्रदर्शयति। कः धर्मः? गोत्वरूपो धर्मः। अतः तत्र लक्ष्यतायाः अवच्छेदकः लक्ष्यतावच्छेदकः इति। एवञ्च लक्ष्यतामितरभिन्नत्वेन प्रदर्शयति यः धर्मः सः गोत्वं। प्रकृते गौः लक्ष्या चेत् लक्ष्यतावच्छेदकं किं? गोत्वम् इति चेत् गौरेव लक्ष्या इति गविविद्यमानां लक्ष्यताम् अवच्छिनत्ति, लक्ष्यतामितरभिन्नत्वेन प्रदर्शयति, लक्ष्यतावच्छेदकं गोत्वम् इति उच्यते। अस्य श्वः प्रायेण अहम् एकं डायग्राम् अपि स्थापयित्वा प्रदर्शयामि, तदानीम् इतोपि सम्यक् ज्ञातुं शक्यते। एवञ्च लक्ष्यतावच्छेदकसमनीयतत्वम् असाधारणत्वम् इति अत्र उच्यते। लक्ष्यतावच्छेदकम् इति विषये एतावदुक्तम् अद्य, एतावत् मनसि स्वीक्रियताम्। अत्र एकः प्रधानः विषयः कः चेत्, प्रायेण नैयन्यायं ये पाठयन्ति ते व्याकरणशास्त्रनियमादिकं सर्वं न वदन्ति, साक्षादेव लक्ष्ये विद्यमानः असाधारणधर्मः लक्ष्यतावच्छेदकः इति उक्त्वा तावत् गृह्यताम् अग्रे गच्छामः इति गच्छन्ति। परन्तु मया अस्मदाचार्यैः एतस्य विषये बहु परिश्रमस्य कृतत्वात् एवम् अन्यदेकं भवति किम् इत्येतत्, तत्र सिद्धवत्कृत्या इति संस्कृतभाषायाम् एकः प्रयोगः वर्तते, लक्ष्ये विद्यमानः असाधारणधर्मः लक्ष्यतावच्छेदकः, एतदुपरि किमस्ति अत्र वक्तव्यम् इति केचित् तथापि भावयन्ति नवीनन्यायं पाठयितारः जनाः। परन्तु यदि अस्माभिः तत्र मूलभूत कान्सेप्ट् प्रमेयं यद्वर्तते तन्न ज्ञायते चेत् पुनः अग्रे क्लेशः भवेत्। अतः आरम्भे एव अयं विषयः तत्र मया विस्तरेण प्रस्तुतः, इतोपि विस्तरेण प्रतिपादनीयम् अस्ति अस्य विषये। एवं ग्रन्थस्य अग्रे अग्रे अध्ययनानन्तरम् इतोपि स्पष्टता अपि जायते, तदानीमपि प्रश्नाः भवन्ति, प्रश्नानाम् उत्तरमपि दीयते। इदानीम् अद्य उक्तं यत् तत् सम्यक् ज्ञातं वा? ज्ञायते। एकः प्रश्नः वर्तते मम, समनियतत्वं नाम ऐडेण्टिकल् सेट् इति वा अथवा टु डिफरेण्ट् सेट्स् वित् ऐडेण्टिकल् अधिकरणम् इति वा? टु डिफरेण्ट् सेट् इति कथनापेक्षया टु डिफरेण्ट् अट्रिब्यूट्स् दट् आर् ईक्वलि काङ्ग्रेण्ट् आर् काङ्ग्रेण्ट् इति वक्तव्यं वा किं वक्तव्यं तस्य, अहं शब्दं न जानामि। मया काङ्ग्रेण्ट् इत्येव there exists B, and wherever there exists B, there exists A. It is like saying the commutative law, it is like 2 into 4 equals 4 into 2. We can also tat sadrisham. So if A exists, B has to exist. And if B exists, A has to exist. So when this rule is satisfied from both the ends, then it is samaniyata.
Got it. If A exists, B has to exist. If we stop at this, it is not Samanyata. If A exists, B has to exist. And similarly, conversely, if B exists, then A has to exist. So the converse also is true. Then it is Samanyata. Right. तथैव इक्वल देशवृत्तित्वं वर्तते तदेव तस्य किमपि सिंबल वर्तते इति मन्ये अहं मैथमेटिक्स मध्ये अन्यः कोऽपि प्रश्नः अस्ति वा अस्तु तर्हि श्वः अनुवर्तयामः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्री हयग्रीवाय नमः।